नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 37तमः श्लोकः अहमत्र पठामि। काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापात्मा विद्येनमिह वैरिणम्। अथ श्लोकस्य पदच्छेदः। कामः एषः क्रोधः एषः रजोगुणसमुद्भवः महाशनः महापात्मा विद्धि येनम् इह वैरिणम्। अथ श्लोकस्य अन्वयः। श्रीभगवान् उवाच एषः रजोगुणसमुद्भवः महाशनः महापात्मा कामः क्रोधः एषः एव येनम् इह वैरिणं विद्धि। अनन्तरं श्लोकस्य सारांशश्च। कस्य प्रेरणया नरेण पापकर्म अनुष्ठीयते इति पार्थस्य प्रश्ने रजोगुणाद् समुद्भवं विषयसुखादीन् अनुभूय अतृप्तिं प्राप्तः कामः अस्य रूपान्तरः क्रोधश्च नरं महापापे नयति। ते नरस्य वैरिणः भवन्तीति त्वं जानीथ। धन्यवादः।